सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अज्ञानं दुःखकारकम्। कस्मिंश्चित् वने कश्चन तक्षकः निवसति स्म। प्रतिदिनं सः वृक्षाणां कर्तनं कृत्वा तान् ज्वालयित्वा कृष्णाङ्गारान् निर्माय विक्रयणं करोति स्म। एकस्मिन् दिने कश्चन मार्गभ्रष्टः अश्वारोही तत् वनं प्राप्तवान्। तक्षकः वृक्षकर्तनकार्यं संलग्नः आसीत्। श्रान्तः क्लान्तः च सः अश्वारोही तक्षकं जलं याचितवान्। माध्याह्नः समयः आसीत्, अतः तक्षकः स्वभोजनं बुभुक्षिताय अतिथये समर्पितवान्, जलं च दत्तवान्। भोजनं प्राप्य सन्तुष्टः अश्वारोही स्वपरिचयं श्रावितवान्। पथिकः पार्श्वराज्यस्य राजा आसीत्। किञ्चित् विश्रामं स्वीकृत्य गमनसमये सः नृपः तक्षकाय धन्यवादं समर्प्य कथितवान्, यदि कदापि किमपि कष्टं भवेत् तर्हि भवान् मम स्मरणं करोतु, अहं निश्चयेन साहाय्यं करिष्यामि। यदा कदापि मम समीपम् आगन्तुम् अर्हति भवान् इति। गच्छता कालेन वनस्थान् सर्वान् वृक्षान् कर्तयित्वा ज्वालयित्वा च कृष्णाङ्गारान् निर्माय तक्षकः विक्रयणं कृतवान्। वनं समाप्तं जातम्। तक्षकः चिन्ताग्रस्तः जातः। अग्रे अर्थार्जनं कथं करणीयम् इति प्रश्नः आगतः। अकस्मात् तस्य मनसि राज्ञः स्मरणम् आगतम्। अतः सः राजधानीं सम्प्राप्य नृपेण मिलितवान्, स्वसमस्यां निवेदितवान् च। राजा महानगरात् बहिः रक्षितं स्वचन्दनवनं तक्षकाय दत्तवान्। कतिपयमासानन्तरं नृपः तक्षकं स्मृत्वा तस्य अवस्थां ज्ञातुं वनम् अगच्छत्। तत्र द्वित्राः वृक्षाः अवशिष्टाः आसन्। तेषां समाप्तेः अनन्तरं किम् इति चिन्तयन् म्लानमुखः तक्षकः रोदनम् आरब्धवान्। एतत् दृष्ट्वा नृपः आश्चर्ययुक्तः अभवत्। चन्दनवृक्षाः कुत्र गताः इति तस्य मनसि प्रश्नः उद्भूतः। राज्ञा पृष्टः तक्षकः उक्तवान्, अहं यथापूर्वं कृष्णाङ्गाराणां निर्माणं कृत्वा विक्रयणं करोमि स्म, अत्रापि तथैव कृतवान् इति। राजा तस्य अज्ञानं ज्ञात्वा मनसि एव हसन् चन्दनवृक्षस्य एकां शाखां कर्तयित्वा विपणिं गत्वा विक्रीय आगच्छ इति आदिश्य तं तक्षकं विपणिं प्रति प्रेषितवान्। विपण्यां चन्दनवृक्षखण्डं दृष्ट्वा क्रेतुम् इच्छुकाः आपणिकाः अहमहमिकया मूल्यवर्धनं कृतवन्तः। तेन 10,000 परिमितेन मूल्येन चन्दनकाष्ठस्य विक्रयणम् अभवत्। तक्षकः एतावत् धनं प्राप्य चन्दनस्य मूल्यं कियत् इति अवगतवान्। अद्यपर्यन्तं चन्दनकाष्ठानि एव दग्ध्वा अङ्गाराः निर्मिताः यत् तत् स्मरन् सः तक्षकः महान्तं पश्चात्तापम् अनुभूतवान्।